विष्णू सहस्रनाम स्तोत्र. श्री विष्णू सहस्रनाम स्तोत्रम. ओम नमो भगवते वासुदेवाय नमः. विश्वं विष्णुर्व षट्कारो भूतभव्य भव्यप्रभु भूतकृत भद्रुव भूतात्मा भूतभावना भूतात्मा परमात्मा च मुक्तानां परमागति अव्ययः पुरुषः साक्षी क्षेत्रज्ञोक्षर एव च योगयोगविन्दा नेता प्रधान पुरुषेश्वर नारसिंहवपु श्रीमान केशवा पुरुषोत्तम सर्व शिव स्थाणुर्भूतान्निधि धीरव्ययः संभवो भावनो भर्ता प्रभवः प्रभुरीश्वरः स्वयंभू शंभुरादित्यः पुष्कराक्षो महास्वनः अनादिनिधो धाता विधाता धातुरुत्तमः अप्रमेयो ऋषिकेशः पद्मनाभो मरप्रभु विश्वकर्म मनुस्पष्टा स्वस्विष्टः स्थविरो ध्रुवः अग्राह्य शाश्वतो कृष्णो लोहिताक्ष प्रतदर्णः प्रभुतश्रिक कुब्धाब्दं पवित्रं मङ्गलं परम ईशानः प्राणदः प्राणुज्येष्ठः श्रेष्ठ प्रजापतिः हिरण्यगर्भो भूर्गर्भो माधव मधुसूदनः ईश्वरो विक्रमी धन्वी मेधावी विक्रमः कर्म अनुत्तमो दुराधर्षः कृतज्ञः कृतिरात्मवान् सुरेशः शरणं शर्म विश्वरेतः प्रजाभवः अहं स्वरस्तरो व्यालः प्रत्ययः सर्वदर्शनः अजस्सर्वेश्वरः सिद्धसिद्धि सर्वादिरच्युतः पुरुषा कपिरमेयात्मा सर्वयोगविनिस्पृतः वसुर्वसुमनः सत्यः समात्मा सन्नित्समः अमोघः पुण्डरीकाक्षो वृषकर्मा वृषाकृतिः रुद्रबहुशिरा बभ्रुविर्षो विश्वयोनि शुचिर्श्रवः अमृतः शाश्वतस्तानुर्वरारोहा महातपः सर्वगः सर्व विद्वानुर्विश्वस्मेनो जनार्दनः वेदो वेदविदव्यङ्गो वेदांगो वेदविकत्विः लोकाध्यक्षः सुराध्यक्ष धर्माध्यक्षः कृतात्कृतः चतुरात्मा चतुर्विहश्वतुर्द्रष्टश्वतुर्भुजः भ्राजिष्णुभोजनं भोक्ता सहिष्णुर्जगत्ताग्दिग्जः अनघो विजयो जेता विश्वयोनिः पुनर्वसुः उपेन्द्रो वामनः प्रांशुरमोघः शुचिरुजिर्तः अतीन्द्रः संग्रह सर्गो धृतात्मा नियमो यमः वेदोपैद्यः योधी सदा योगी वीरः माधव मधुः अतीन्द्रियो महामायो महत्साहो महाबलः महाबुद्धिर्मर्यः वीर्यो महाशक्तिर्महाद्युतिः अनिर्देशवपुः श्रीमानने आत्मा महादीर्घुकः महेश्वासो महिर्भर्ता श्रीनिवासः संतागती अनिरुद्धः सुरानन्दो गोविंदो गोविंदापति मरीचिर्दमनः हंसः सुपूर्णो भुजगोत्तमः हिरण्यनाभः सुतपाः पद्मनाभः प्रजापतिः अमृत्यः सर्वदृक् सिंहः सन्धाता सन्धिमान् स्थिरः अजो दुर्मर्शनः श्वास्ता विश्वतात्मा सुरारिः गुरुतमो धाम सत्यः सत्यपराक्रमः निमिषः स्रग्वी वाचस्पतिरुदारदिः अग्रनिग्रामणिः श्रीमान् न्यायो नेता समीरणः समश्रमूर्धा विश्वात्मा सहस्राक्षः सहस्रपात आवर्तनो निवर्तात्मा
संवृत्तः संप्रदनः अहं सवर्तको बहिर्ननीलो धरणीधरः सुप्रसादः प्रसन्नात्मा विश्वभुग्वित्वभू सत्कर्ता सत्कृतः साधुर्जनो नारायणो नरः असंख्यो प्रमेयात्मा विशिष्टः शिष्टकृच्छ्रुच्छे सिद्धार्थ सिद्धसंकल्प सिद्धिदाः सिद्धिसाधनाः वृक्षा हि वृषभो विष्णुवृषपर्वा वृषधरः वर्धनो वर्धमानश्च विविक्तः श्रुतिसागरः सुबीजो दुर्धरो वाग्मी महेन्द्रो वसुदो वसुः नैकरूप बृहद्रूपः क्षितिविष्टः प्रकाशनः ओजस्तेजो द्युतिधरः प्रकाशात्मा प्रतापनः हृदः स्पष्टक्षरो मंत्रक्षुर्भास्करद्युतिः अमृतांशुध्रुव भानु शशबिंदुः सुरेश्वरः औषधं जगतः सेतुः सत्यधर्मपराक्रमः भूतभव्य भव्यनाथः पवनः पावनो नलः कामः कामकृत्यान्तकः कामः कामप्रदः प्रभुः युगादि कृद्युद्गावर्तो नेकमायो महाशनः अदृश्यो व्यक्तिरूपच्च सहस्रचिदतन्त्यजित इष्टो विशिष्ट शिष्टेशः शिखण्डी नशुः वृषः क्रोधः क्रोधकृतार्ता विश्वबाहुर्महीधरः अच्युतः प्रतितः प्राणः प्राणदो वासवानुजः अपरान्निधिरधिष्ठानम प्रमतः प्रतिष्ठित स्कंदधर धुर्या वरदो वायुवाहनः वासुदेव बृहद्वारनारादिदेव पुरन्दरः अशोकस्तारनस्तारः शूरः शौर्यजनेश्वरः अनुकूलः शतावर्यः पद्मी पद्मनिभीक्षणः पद्मनाभरविन्दाक्षः पद्मगर्भः शरीरभूतं महार्धिरथो वृद्धात्मा महाक्षो गुरुध्वजा अतुलः शर्भो भीमः समयोज्ञ हविहर्यः सर्वलक्षणलक्षण्यो लक्ष्मीवान् समन्तिजयः विक्षरो रोहिता मार्गो हेतुर्दामोदरः सहः महीधरो महाभागो वेगवान् मिताक्षः क्षणः उद्धवः क्षोभनः देवः श्रीगर्भपरमेश्वरः करणं कारणं कर्ता विकर्ता गहनो गुहः व्यवसायो व्यवस्थानः संस्थानो स्थानदो ध्रुवः परर्धिः परमस्पष्टः तुष्ट सुभेक्षणः राम विराम विरजो मार्गेणीयो नयोनयः वीरः शक्तिमतां श्रेष्ठो धर्मो धर्म विद्युतमः वैकुण्ठः पुरुषः प्राणः प्राणद प्रवण पृथु हिरण्यगर्भ शत्रुघ्नो व्याक्तो वायुरथोक्षजः ऋतुः सुदर्शनः कालः परमश्रेष्ठिपरिग्रहः उग्रः संवत्सरो दक्षो विश्राम विश्वदक्षिणीः विस्तारः स्थावरस्नायुः प्रमाणं बीजमव्ययम् अर्थोऽनर्थो महाकोशो महाभोगो महाधनः अनिर्विण्यस्तविष्टः भूर्मर्दियुपो महामखः नक्षत्रनिर्नक्षत्री क्षमः क्षामसम्मिनः यज्ञ युज्यो महेक्षश्च क्रतुः संतागति सर्वदर्शी विमुक्तात्मा सर्वज्ञो ज्ञानमुक्तमम सुव्रतः सुमुखः सूक्ष्म सुघोषः सुखदः सुहतः मनोहरा जितक्रोधी वीरबाहुर्विदारणः स्वापनः स्ववशो व्यापी नेकात्मनेककर्मकृत वत्सरो वत्सलो वत्सी रत्नगर्भो धनीश्वरः धर्मगुप्धर्मकुधर्मी सदसक्षम अविज्ञाता सहाश्रुविधाता कुतलक्षणः गभस्तिमिनी स्वस्तस्त सिंहभूत महेश्वरः आदिदेवो महादेवो देवशो देवभद गुरुः उत्तरो गोपति गोर्पात्पा ज्ञानगम्भ्याम पुरातनः शरीरभूतभृद भोक्ता कपीन्द्रो भूरि दक्षिणः सोमपमृतपः सोमः पुरुजितः पुरुषोत्तमः विनयजय सत्यसन्धो दाशर्यः सान्त्वनापति जीवो विनयिता साक्षी मुकुन्दो मितः विक्रम अभोनिधिरनन्तात्मा महादधिशयन्तकः अजो महार्मः स्वभावे जितान्मित्रः प्रमोदनः
आनंदो नंदनंदनः सत्यधर्मात्रिविक्रमः महर्षी कपिलाचार्यः कृतज्ञो मेदिनीपतिः त्रिपदश्रीदशदक्ष महाशृंगः कृतान्तकृत महावरः गोविन्दः सुरेश कनकांगदी गुह्यो गभीरो गहनो गुप्तचरः कदाधर वेंधा स्वागुंदजित कृष्ण दृढं संकर्षणच्युत वर्णो वारुणो वृक्ष पुष्कराक्ष महामनः भगवान बगहा नंदी वनमाली हलायुधः आदित्य ज्योतिरादित्य सहिष्णुर्गतिस्तत्तमः सुगन्ध्वा षण्डपरशूद्रारुणो द्रवीणप्रदः दिव्यस्फुर्क सर्वदृग्यासो वाचस्पतिरनयोनिजः त्रिसामा सामगः सामनिर्वाणं भेषजं भिषक संन्यासकृच्छमः शान्तो निष्ठा शान्तिपारायणः शुभांगशान्तिदस्पृष्टा कुमुदः कुवलेशः गोहितो गोपतिगोर्ता वृक्षभाषो वृक्षप्रियः अनिवर्ती निवृत्तात्मा संक्षेप्ता क्षेमकुच्छिष्वः श्रीवत्सवक्षः श्रीवासः श्रीपतिः श्रीमन्तावरः श्रीधः श्रीशः श्रीनिवासः श्रीनिधिः श्रीविभावनः श्रीधरः श्रीकरः श्रेयः श्रीमा लोकत्रयाश्रयः स्वक्षं स्वगन्धं शतानन्दो नन्दिज्योतिर्गणेश्वरः विजितात्मा विधेयात्मा सत्कीचिनि च संशयः उद्दीर्णं सर्वतः शूरनिक्षः शाश्वतस्थिरः भूषयो भूषणे भूतिर्विशोकः शोकनाशनः अर्चिताश्मानच्युतः कुम्भो विशुद्धात्मा विशोधनः अनिरुद्धप्रतिरतः प्रद्युत्मोमितविक्रमः कालनेमिः वीरः शौरी शूरजनेश्वरः त्रिलोकात्मा त्रिलोकेशः केशवा केशिहा हरि कामदेव कामपालकामिकान्तकृपा कृतागमः अनिर्देश्ववशुपुष्पिष्णुवीरोन्नतो धनञ्जयः ब्रह्मणो ब्रह्मकृदः ब्रह्मा ब्रह्म ब्रह्मविवर्धनः ब्रह्मविद ब्राह्मणो ब्राह्मी ब्रह्मज्ञो ब्राह्मणप्रियः महाक्रमो महाकर्मा महातेजा महोरगः महाकृतर्म यज्वा महायज्ञो महाहव्यः स्तव्यः स्तवप्रियः स्तोत्रं स्तुतिः स्तोत्रा रणप्रियः पूर्णः पूरयिता पुण्यः पूर्तिकीर्तिर्नामयः मनुजवस्तिस्तरकरो वसुरेता वसुप्रदः वसुप्रदो वासुदेवो वसुर्वसुमनः हवी सदती सत्कृती सत्ता सत्तती सत्परायण शूरसेन युधिश्रेष्ठ सन्निवासः सुयामनः भूता वासो वासुदेवः सर्वसुनिलयोः दर्पः द्रपदो दृप्तो दुर्धो तथापराजितः विश्वमूर्तिमहार्दु मूर्तिदीप्तमूर्तिरमूर्तिमान् अनेकमूर्तिरव्यक्तः शतमूर्तिशताननः ऐकोनिकः सौवाहकः किं यतत पदमनुत्तमं लोकबन्धु लोकनाथो माधव भक्तवत्सलः सुवर्णवर्णो हेमांगो वरांगक्ष्वन्नागन्दी विरहा विषमः शून्यो घृताक्षीरचलक्षलः अमानी मानदो मान्यो लोकस्वामी त्रिलोकधृक सुमेधा मेजदो धन्यः सत्यमेधा धराधर तेजोवृषा श्रुतिधरः सर्वशस्त्र भृतान्वरः प्रग्रहो निग्रहो व्यग्रो नैकशृङ्गो गताग्रजः चतुर्मूर्तीश्वरतुभार्हु शर्तुर्व्यह श्वर्तुर्गती चतुरात्मा चतुर्भावश्वेर्द विभेदकपात समार्वतो निवृत्तात्मा दुर्जयो दूरतिक्रमः दुर्लभो दुर्गमो दुर्गो दुरावासो दुरारिहा शुभांगो लोकसारंग संतुस्तनवर्धनः इंद्रकर्मो कर्मा महाकर्मा कृतकर्मा कृतागमः उद्धवः सुन्दरः सुन्दोः रत्ननाभः सुलोचनः अर्को वाजसनः शृङ्गी जयन्तः सर्वविजयी सुवर्णबिन्दुरभोक्षं सर्ववागी सर्वेश्वरः महाद्वतो महागर्तो महाभूतो महानिधि कुमुदः कुन्दरः कुन्दः पर्जन्यं भावनो पावनो नीलः अमृतोषर्मृतवपु सर्वज्ञः सर्वतोमुख सुलभः सुवृत्तः सिद्धः शत्रुजिच्छतुपानः निगृधः दुबंबरश्वस्तश्वानुरान्ध्र विशुदनः सहस्रार्ची सप्तजिः सप्तेन्धा सप्तवाहनः
अमूर्तिरघो चिन्त्यो भयकृदनाशनः अनुर्भयत्पुरुषः स्थूलगुणभ्रो निर्गुणो महानः अधृतस्वर्धृतः स्वास्य प्रागंशो वंशवर्धनः भारभृत कथितो योगी योगीशः सर्वकामदः आश्रमः श्रमणः श्राम सुपर्णो वायुवहनः धनुर्धरा धनुर्वेदो दण्डो दमयिता दमः अपराजितः सर्वसो नियतः नियमो यमः सत्ववान् सात्विक सत्य सत्यधर्मपरायणः अभिप्रायः प्रियार्हो हे प्रियकृत प्रीतिवर्धनः विहाय सगती ज्योती सौरचीर्तभूर्द्विभुव रविर्विरोचनः सूर्यः सविता रविलोचनः अनन्तो भूतभुग्योक्ता सुखदो नैकजोग्रजः अनिर्विघ्नः सदार्मर्षि लोकाधिष्ठानमद्भुतः सनातनं तम कपिलः कपिरव्यः स्वस्तिन्दं स्वस्कृत स्वस्ति स्वस्ति भ्रूक स्वस्ति दक्षिणः अद्रोरः कुण्डलीचक्री विक्रमूर्जितशासनः शब्दान्तिकः शब्दसः शिशिरः शर्वरिकरः अक्रूरः पेशलदक्षो दक्षिणः क्षमिनान्वर विद्वतमा वितभयः पुण्यश्रवणकीर्तनः उत्तरोनो दुष्कहित्तिः पुण्यदुःखस्वप्ननाशनः विरहारक्षणः सन्तो जीवनः पर्यवस्थितः अनन्तरूपन्नन्त श्रीजीर्तमर्न्युर्भयापः चतुरश्रो गभीरात्मा विद्यशो व्याधिशो दिशः अनार्धिर्भूर्भुव लक्ष्मी सुवीरो रुचिनानन्द जननो जनजन्मार्धिर्भीमो भीमपराक्रमः आधार निर्योगधाता पुष्पहासः प्रजागरः ऊर्ध्वध्व सत्पचारः प्राणदः प्रणवपनः प्रमाणं प्राणनिलयः प्राणर्भूत प्राणजीवनः तत्त्वं तत्त्वविदेकात्मा जन्ममृत्युर्जरातिगः भूर्भुवस्व स्वत्सुरुस्तारः सविता प्रपितामहः यज्ञो यज्ञपतिर्यज्वा यज्ञाङ्गो यज्ञवाहनः यज्ञभृद यज्ञकृद यज्ञ यज्ञसाधनः यज्ञान्तकृद यज्ञगृहमन्नमन्नाद एव च आत्मयोगी स्वयं जातो वैखानः सामगायनः देवकीनन्दनः स्पष्टा चितिक्षः पापनाशनः शङ्खभ्रुनन्दकिचक्रिशारङ्गधन्द्वा गङ्गाधरः रथाङ्गनापाणिरक्षभ्य सर्वप्रणाहायुधः श्रीसर्वप्रहारणायुधः ॐ नम इति वनमाली गदी शार्दी शंखी चक्री चनंदकी श्रीमान नारायण विष्णु वासुदेव अभिरक्षतु इति. इथे श्री विष्णू सहस्रनाम श्रोताचा पाठ समाप्त होतो. व्हिडिओ आवडल्यास व्हिडिओला कमेंट जरूर करा, सबस्क्राईब करा, शेअर करा. धन्यवाद.